खण्डाचन्द्रघण्टारणी रामवरप्रदा मारणी ग्रहुद्भवा च शिवाघोरा भयानक विष्णुप्रिया महामायानन्दगोपग्रहोद्भव मङ्गलाजननी चण्डी महाकृद्वा भयङ्करी विमलाभैरवीनिन्द्रा जातिरूपा मनोहरा तृष्णानिन्द्राच्युदा मायाशक्तिरमाया मनोहरा तस्मे देव्ये नमस्तस्यै सर्वरूपेण संस्थिता नमस्तस्यै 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 नमो नमः भवानी च भवानी च भवानी, भवानी चोच्यते बुधे भकारस्तु भकारस्तु भकारः केवलः शिवः महाचण्डे शिवाघोरा महाभीमा भयानका काञ्चिनी कमला विद्या महारोगविमर्दनी गुह्यचण्डी घोरचण्डी चण्डत्रैलोक्यदुर्लभा देवानां दुर्लभा चण्डी चो मलसंमता। अप्रकाश्या महादेवी प्रिया रावणमर्दिनी मत्स्य प्रिया मांसृता मत्स्य मांसबलिप्रिया मदमत्ता महानित्या भूतप्रमथसङ्गता महाभागा महारामा धान्यदा वस्त्रधामणिराज्यादि सदा विषयवर्दिनी मुक्तिदा सर्वदा चण्डी महाविपदनाशिनी रुद्रधेया रुद्ररूपा रुद्राणि रुद्रवल्लभा रुद्रशक्ति रुद्ररूपा रुद्रमुखसमन्विता शिवचण्डी महाचण्डी शिवप्रेतगणान्विता भैरवी परमाविद्या महाविद्या च षोडशी सुन्दरी पूज्या महात्रिपुरसुन्दरी गुह्यकाली भद्रकाली महाकालविमर्दिनी कृष्णा स्वरूपा च जगन्मोहनकारिणी अतिमन्त्रा महालज्जा सर्वमङ्गलदायिनी गौरतन्त्री भीमरूपा भीमा देवी मनोहरा मङ्गला मङ्गलासिद्धिदायिनी सर्वदा शिवा स्मृतिरूपा कीर्तिरूपा योगेन्द्रिरपि सेविता भयानका महादेवी महादुःखविनाशिनी चण्डिका च शक्तिहस्ता च कौमारी सर्वकामदा वाराही च वाराहस्य इन्द्राणीशक्रपूजिता माहेश्वरी महेशस्य महेशगणभूषिता चामुण्डा नारसिंहिं च चा नरसिंहशत्रुविमर्दनि सर्वशत्रुप्रशमनिं सर्वरोग्यप्रदायिनी इति सत्यं महादेवी सत्यं सत्यं वदाम्यह सत्यं सत्यं वदाम्यह